अथ पुरुषसूक्तम् ॐ सहस्रशीर्षा पुरुषः सहस्रा सहस्रपात् स भूमिम् विश्वतो हृत्वा अत्यतिष्टदशाङ्गुलम् पुरुषयवेदग् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वशेषा यदन्ने नातिरोहति एतावानः स महिमा अतो जायंश्च पुरुषः पादोश्च विश्वा त्रिपादस्यामृदम् दिवे त्रिपाधूर्द उदयत्पुरुषः पादोऽ स्ेहाभवत् पुनः ततो विश्वं व्यक्रामतशाशनशनेऽभे तस्माद्विराडजयत विराजोऽधिपुरुषः स जातो अत्यरिश्चातश्चाद्भूमिमथो पुरः यत्पुरुषेण हविष देवायज्ञमतन्मता वसन्तो अस्यासि राज्यम् ग्रीष्मयद्म शरद्धवी सप्ताशासनपरिधयस्त्रिसप्त देवा यज्ञन्वतन्वानन् अवध्नन् पुरुषम् पशुम् प्रहरसि प्रोक्षन् जातमग्रतः तेन देवा ज तस्माज्जज्ञात् पृषदाज्यम् पशौस्ताश्चचक्रे आरण्यान् आरण्यान्ग्राम्याश्च ये तस्माज्जज्ञात्सर्वभूतः रुचसामानि जज्ञिर छन्दाग्ंसिजज्ञिर तस्माजुस्तस्मादजायत तस्मादक्ष्वा अजायन्त एकेचोभयादतः गावो हजध् तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुकतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावोरुपाद उच्यते ब्राह्मणोऽशमुखमासीद्बाहू राजन्यकृतः उरुदशयद्वयस्य पद्व्यागुं शोद्र अजायत चन्द्रमा मनसो जातः चक्षुषु जी माउली तो मूर्ति विठलाची विठला माया बापा विठू माउली तू दिरंगा गाय तुझी माया सांगुशी दिरंगा संसाराची पंढरी तू दिली पांडुरंगा डोळ्यातून नवा आहे चंद्रभागा अमृताची गोडी आज आलिया भंगा

कर सेवा के सतु आई लेकर सेवा के सई आकर सेवा के सतु आई पांग ङ्गेड कस तुझा उपचारा जगितो ओ माझा जीव माधा विठाईल माय बापा जन्मभरि पूजा पूझा जन्म जन्मभरि पूजा तुझा पाऊलांचे माउलीत मूर्ती विठलाची पाण्डुरङ्ग विट्वु जगाची माउली तो मूर्ती विठ्ठलाची विठ्ठला माया बापा विठू माउली